శారదాంబ మీ సర్వాంగీణ వ్యక్తిత్వ వికాసానికి శ్రీ శారదార్చన యూట్యూబ్ ఛానల్ను దయచేసి వీక్షించండి, సబ్స్క్రైబ్ చేసుకోండి, షేర్ చే ॐ नमो भगवते रामकृष्णाय। श्री सदाशिव ब्रह्मेन्द्र गुरुदेवुल वारु रचिंचिन अद्भुतमैन कीर्तन सर्वं ब्रह्ममयम्। ॐ तत्सत् ॐ सर्वं ब्रह्ममयं प्रेरे सर्वं ब्रह्ममयं प्रेरे सर्वं ब्रह्ममयम्। सर्वं ब्रह्ममयम् प्रेरे सर्वं ब्रह्ममयम् प्रेरे सर्वं ब्रह्ममयम् सर्वं ब्रह्ममयं प्रेरे सर्वं ब्रह्ममयं सर्वं ब्रह्ममयं किं वचनीयं किमवचनीयं किं वचनीयं किमवचनीयं सर्वं ब्रह्ममयं सर्वं ब्रह्ममयं सर्वं ब्रह्ममयं सर्वं ब्रह्ममयं प्रेरे सर्वं ब्रह्ममयं प्रेरे सर्वं ब्रह्ममयं सर्वं ब्रह्ममयं।